श्री गुरुचरणारविन्दाभ्यां नमो नमः। श्रीरामचन्द्रपरब्रह्मणे नमो नमः। चूडामणिकृतविधुः वलयीकृतवासुकिः भवो भवतु भव्याय लीलाताण्डवपण्डितः। इदानीं साधनवैधर्म्यप्रकरणे अवशिष्टभागं पश्यामः। द्रव्यारम्भः चतुषु स्यात् इति अस्माभिः दृष्टमेव। अत आकाशशरीरिणाम् अव्याप्यवृत्तिक्षणिकः विशेषगुण इष्यते इति कार्यकम्। आकाशे शरीरे च शरीरिणाम् इत्युक्ते आत्मा आकाशे आत्मने च अव्याप्यवृत्तिः क्षणिकः क्षणिकवृत्तिः इति विशेषगुणाः वर्तन्ते। ते एव गुणद्वयमेव साधर्म्यं तेषामित्युक्ते तयोः गुणद्वयमेव साधर्म्यम् इत्युच्यते। अतः आकाशेपि आकाशात्मनाम् अव्याप्यवृत्तिः क्षणिकविशेषगुणवत्वं च साधर्म्यम्। आकाश आत्मनाम् अव्याप्यवृत्तिः क्षणिकविशेषगुणवत्वं च। आकाशस्य विशेषगुणः शब्दः। आकाशे विशेषगुणः कः भवति? शब्दः भवति। स च अव्याप्यवृत्तिः। तत् शब्दः तु सदा अव्याप्यवृत्तिः एव भवति। यतः तदेव उच्यते ग्रन्थकारेण, स्वयमेव उच्यते। पश्यामः, यदा किञ्चित् अवच्छेदेन शब्दः उत्पद्यते तदा अन्यावच्छेदेन तदभावस्य शब्दः। अव्याप्यवृत्तिः अस्माभिः दृष्टमेव, तत्र संयोगादिषु दृष्टमेव। यत्र संयोगः वर्तते तत्र संयोगाभावः अपि वर्तते। स्व अत्यन्ताभावसमानाधिकरणं, स्वस्य अत्यन्ताभावेन सह समानाधिकरण्यं वर्तते, तदेव भवति अव्याप्यवृत्तिः। शब्दः कालावच्छेदेन देशावच्छेदेन जायते। यस्मिन् काले जायते तस्मिन् काले एव श्रूयते, तदनन्तरम् एकघण्टानन्तरं वा अन्यत् दिने वा तत्र न श्रूयते। तदेव यस्मिन् देशे भवति तस्मिन् देशे एव किञ्चित् देशपर्यन्तमेव तत्र श्रूयते, अन्यत् देशे तु न श्रूयते। शब्दः एकत्र वर्तते, एकत्र न वर्तते। अतः अव्याप्यवृत्तिः तत्र वर्तते। तदा अन्यावच्छेदेन तद् अभावस्यापि सत्त्वात्। तदेव यदि आत्मनि पश्यामः, ज्ञानमपि क्षणद्वयं तिष्ठति इति अस्माकं दृष्टमेव। ज्ञानमपि शरीरावच्छेदेन उत्पद्यते। आत्मनि प्रतिशरीरेषु आत्मा वर्तते इत्येव खलु वयं वदामः। यदि आत्मनि सुखं वर्तते चेत् सुखम् उत्पद्यते, तत्रैव सुखाभावः, दुःखम् उत्पद्यते, दुःखाभावः अपि भवितुमर्हति। अतः तत्र शरीरावच्छेदेन उत्पद्यमानः सुखदुःखादीनि अव्याप्यवृत्तिः। अतः आत्मनि अपि अव्याप्यवृत्तिः वर्तते, आकाशे अपि अव्याप्यवृत्तिः वर्तते। अनन्तरम् उक्तं खलु क्षणिकः विशेषगुणः। तत् किमिति ग्रन्थकारः वदति। क्षणिकत्वं च तृतीयक्षणं वृत्तिध्वंसप्रतियोगित्वं। तृतीयक्षणे तस्य वर्तमानत्वं न भवति, तत्र ध्वंसमेव भवति प्रतियोगितासम्बन्धेन इति वक्तुं तत्र वर्तते। यतः शब्दज्ञानमपि क्षणद्वयमेव तिष्ठति, इच्छा अपि क्षणद्वयमेव तिष्ठति, सुखमपि क्षणद्वयमेव तिष्ठति, शब्दः अपि क्षणद्वयमेव तिष्ठति। एवमेव खलु। अतः तृतीयक्षणे तस्य नाशः भवेत्। अतः तदेव क्षणिकवृत्तित्वं, क्षणिकगुणः, विशेषगुणः इति। योग्यविभुविशेषगुणानां स्वोत्तरवृत्तिविशेषगुणनाश्यत्वात् प्रथमशब्दस्य द्वितीयशब्देन नाशः। इत्युक्ते तत्र किं वदति, कार्यकारणयोः अधिकरणम्। अत्र किं भवति, नश्यमानः गुणः भवति अधिकरणं, नाशः प्रतियोगितासम्बन्धेन प्रतियोगिनी वर्तते। द्वितीयक्षणे उत्पद्यमानः गुणः किं करोति, प्रथमक्षणे वर्तमानं गुणं प्रतियोगितासम्बन्धेन तत्र नाशयति। यदि घटः वर्तते, घटे रूपमपि वर्तते, घटे रूपं वर्तते खलु, नाशः यदि वर्तते, घटः रूपं संयोगः इति वर्तते चेत्, संयोगः उत्तरवर्ती गुणः एव खलु। तत्र नाशकारणतावच्छेदकं रूपं संयोगे भवति खलु, संयोगे नाशकारणतावच्छेदकं भवति रूपस्य। परन्तु घटरूपे संयोगनाशे घटस्य रूपस्य नाशः भवति वा इत्युक्ते नाशः। संयोगः नास्ति चेदपि घटे रूपं भवत्येव। अतः अन्यद् विचारः भवतां किम् उक्तम् इत्युक्ते स्वोत्तरवर्ति गुणेन
योग्य विभुविशेषगुणानां स्व उत्तरवर्ती विशेषगुणनाश्यत्वात् प्रथमशब्दस्य द्वितीयशब्देन नाशः। यदा द्वितीयशब्दः तृतीयक्षणे उत्पद्यते तदा प्रथमशब्दः तत्र नाशः भवति, क्षणद्वयावस्थायी एव भवति शब्दः इत्युक्तं। तत्रापि किम् उक्तं? योग्य। योग्य इत्युक्ते प्रत्यक्षयोग्यं, विभु इत्युक्ते विभुपदार्थेषु वर्तमानत्वं, गुणाः विशेषगुणाः। तादृशविशेषगुणाः न नश्यन्ति कथं? स्व उत्तरवृत्तिविशेषगुणनाश्यत्वं। स्वस्य उत्तरं ये गुणाः उत्पद्यन्ते तैः गुणैः प्रथमगुणस्य प्रथमे स्थितगुणस्य नाशः स्यात्। तद्गुणं किं कथं भवेत्? योग्यमपि भवेत्, विभुसमवेतमपि भवेत्, विशेषगुणः अपि भवेत् इति एव स्वीकरणीयं भवति। अतः रूपनाशः किमर्थं न भवति? घटः अस्ति, घटे रूपम् अस्ति, घटस्य संयोगः अस्ति। यदि संयोगः उत्पद्यते चेत् संयोगगुणानन्तरं स्व उत्तरवर्ती गुणानन्तरं रूपस्य नाशः स्यात्। भवति वा? इत्युक्ते न भवति। अतः अन्वयव्यभिचारः इत्युक्ते नासपदेन विभुविशेषगुणः एव स्वीकरणीयं। विभुविशेषगुणः एव स्वीकरणीयम् इत्युक्ते विभुसमवेतगुणाः, विभुपदार्थेषु वर्तमानगुणाः एव। घटः विभुपदार्थं तु नास्ति खलु, अतः विभुसमवेतगुणाः एव स्वोत्तरवर्तिगुणेन नश्यन्ति, अन्यथा नास्ति इति। विभु तदा एवम् उच्यते, विभुगुणत्वं संख्यापरिमाणभावनाख्यसंस्कारेषु वर्तते खलु, भावनाख्यसंस्कारमिति विभुगुणः एव। अतः उत्तरवर्तिना ज्ञानेन संस्कारस्य नाशः भवति वा इत्युक्ते न भवति खलु। अत्र अन्वयव्यभिचारः भवति खलु इत्युक्ते अतः एव योग्यम् इति पदमपि अत्र दत्तं। योग्यम् इत्युक्ते प्रत्यक्षविषयत्वं। यदि भावनाख्यसंस्कारः अतीन्द्रियविषयः तत्तु प्रत्यक्षविषयः नास्ति, अतः अतीन्द्रियविषयेषु एवं नाशः न भवति। प्रत्यक्षे ये भवन्ति तेषामेव नाशः इत्युक्ते। तदा सति द्वित्वस्य अग्रिमक्षणे तस्य नाशः भवेत्। अतः द्वित्वं यदा उत्पद्यते, इत्युक्ते अयमेकः अयमेकः इति अपेक्षा बुद्धिः वर्तते प्रथमक्षणे, तदनन्तरं तत्र द्वित्वत्वं वर्तते, तदा अनन्तरं निर्विकल्पद्वित्वम् उत्पद्यते, तदनन्तरम् अपेक्षा बुद्धिनाशः, तृतीयक्षणानन्तरम् अपेक्षा बुद्धिनाशः, तदा द्वित्वस्यापि नाशः एतद् भवति खलु। द्वित्वस्य अग्रिमक्षणे एव तस्य नाशः स्यात् इत्युक्ते अत एव अत्र विशेषगुणानाम् इति विशेषपदमपि उक्तं। द्वित्वं न विशेषपदम्, अतः तत्र तस्य नाशः न स्यात् स्व उत्तरवृत्तिगुणनाश्यत्वात् इति तत्र उक्तं। यदि एवं ज्ञानादीनामपि द्वितीयक्षणे नाशः भवति। अपेक्षाबुद्ध्या यद् ज्ञानं वर्तते तत्तु क्षणत्रयं तिष्ठति, ज्ञानमेव तिष्ठति, इच्छादिषु तावत् नास्ति। अतः ज्ञानादिकं यदा आत्मनि विभौ शरीर अवच्छेदन उत्पद्यते, विभुपदार्थः खलु आत्मा, आत्मनि शरीरावच्छेदेन भिन्नभिन्नशरीरेषु यदा उत्पद्यते ज्ञानादिकं, तदा घटादि अवच्छेदेन तदभावः अस्यैव। यदा ज्ञानं घटादि अवच्छेदेन, घटादिषु वर्तते वा ज्ञानम् इत्युक्ते शरीरेषु न वर्तते। अतः अवच्छेदने यत्र तत्र भावः वर्तते, अभावः अपि वर्तते इति कारणात् अव्याप्यवृत्तिरेव भवति ज्ञानादीनामपि, तदेव सर्वस्यापि अव्याप्यवृत्तिः एव भवति इत्युक्तम्। एवं ज्ञानादिकमपि क्षणद्वय अवस्थायि इत्थं च अव्याप्यवृत्तिविशेषगुणवत्वम्, अव्याप्यवृत्तिरपि विशेषगुणः, तादृश अव्याप्यवृत्तिगुणवत्वमपि क्षणिकविशेषगुणवत्वं, क्षणिकमपि तृतीय क्षणध्वंसप्रतियोगित्वमपि क्षणिकविशेषगुणत्वं, तदपि विशेषगुणः एव। एतत् द्वयमपि तयोः वर्तते। कयोः वर्तते? आकाशे आत्मनि च वर्तते इति उक्तं। पृथिव्यादौ रूपादिविशेषगुणः अस्ति, अतः अव्याप्यवृत्ति इत्युक्तं। यदि पृथिव्यादौ रूपादिः विशेषगुणः भवति खलु, तस्यापि नाशः स्यात्। यदा उत्तरवर्तिगुणेन यदा संयोगः इत्यादिकं वयं वदामः, तदा तु संयोगः भवति चेत् पृथिव्यादौ रूपस्य नाशः भवति वा, घटस्य रूपनाशः भवति वा इत्युक्ते नास्ति इति अस्माभिः चर्चितमेव आसीत्।
यतः विशेषगुणः अस्ति इति अव्याप्यवृत्तिः इत्युक्ते तत्र रूपादिषु विशेषगुणः वर्तते अतः अव्याप्यवृत्तिः नास्ति रूपस्य अव्याप्यवृत्तिः नास्ति यत्र घटे रूपं वर्तते चेत् घटे रूपं भवत्येव अव्याप्यवृत्तिः घटे रूपं भवति रूपं न भवति इति तत्र अव्याप्यवृत्तिः नास्ति किन्तु अस्माकं लक्षणे अव्याप्यवृत्तिः इति उक्तत्वात् तत्र समन्वयः न आवश्यकः अतः न दोषः इति पृथिव्यादौ अव्याप्यवृत्तिः संयोगादिः अस्ति खलु भवतु रूपं नास्ति चेत् पृथिव्यादौ संयोगः विभागः इति गुणः वर्तन्ते खलु ते तु तत्र अव्याप्यवृत्तिः वर्तते एव खलु पृथिव्या तत्रापि एवं भवति खलु इत्युक्ते लक्षणस्य तदा विशेषगुण इत्युक्तं संयोगादिषु विशेषगुणवत्वं नास्ति अत एव तद्वारणार्थमेव विशेषगुण इत्युक्तं न च रूपादीनामपि कदाचित् तृतीयक्षणे नाससम्भवात् क्षणिकविशेषगुणवत्वं क्षित्यादौ अतिव्याप्तम् इति वाक्यं तदेव वदति रूपादीनामपि कदाचित् तृतीयक्षणे नाससम्भवात् कदाचित् सर्वत्र रूपस्य सर्वदा तु कालं बहुकालं तिष्ठति मासत्रयमपि तिष्ठति वर्षत्रयमपि तिष्ठति अनेकवर्षाण्यपि रूपं तत्र वर्तते एव रूपस्य नाशः तावत् न भवति अतः यावत्पर्यन्तं द्रव्यस्य नाशः न भवति तावत्पर्यन्तं रूपः तत्र स्थातुं शक्यते एव किन्तु कदाचित् यदि घटः उत्पन्नघटः यदि हस्तात् नीचे पतितः भवेत् चेत् तत्र घटनाशः भवेत् अतः घटस्य रूपस्यापि नाशः द्रव्यस्य नाशे रूपनाशः भवेत् अन्यथा यदि द्रव्यं वर्तते चेत् तत्र रूपमपि वर्तते अतः तृतीयक्षणे नाशसम्भवः तृतीयक्षणे एवमपि पातनेन वा मुद्गरपातेन वा तत्र नाशस्य सम्भवः भवति खलु तत्र क्षणिकविशेषगुणवत्वं तत्र तृतीयक्षणे नास्ति ध्वंसप्रतियोगित्वं वर्तते क्षणिकविशेषगुणवत्वं वर्तते खलु क्षित्यादौ अतः अतिव्याप्तं भवतां लक्षणम् इत्युक्ते चतुः क्षणवृत्तिजन्य आवृत्तिजातिमद्विशेषगुणत्वस्य तदर्थत्वात् अस्माकम् अर्थः क्षणत्रयं वर्तनीयं चतुः क्षणपर्यन्तं वृत्ति तत्र जन्य आवृत्तित्वं जातिमद्विशेषं गुणवत्तस्य तदर्थत्वात् इति तत्र उक्तम् आसीत् चतुः क्षणवृत्ति जन्य आवृत्तित्वं वर्तते इति तत्र चतुः क्षणवृत्तिजन्य तद् आवृत्तिजातिः तत्र शब्दः भवति यतः चतुः क्षणवृत्तिजन्यवृत्तिरेव रूपादिषु भवति आवृत्तिः रूपादिषु न भवति तत्र चतुः क्षणपर्यन्तं या रूपं तु तिष्ठति एव चतुः क्षणवृत्तिजन्य आवृत्तिजातिमत् विशेषगुणवत्वम् इति तत्र वयम् उक्तम् ततः रूपादिषु तत्र न भवति किन्तु यदि चतुः क्षणवृत्ति जन्य आवृत्तिजातिमत् विशेषगुणत्वस्य तदर्थत्वात् इत्युक्ते तदा चतुः क्षणवृत्तिजन्य तदवृत्तिजातिः शब्दत्वजातिः ज्ञानत्वजातिः सुखत्वजातिः जन्यम् इति पदं किमर्थं तत्र उक्तम् इत्युक्ते जन्यम् इति पदम् ईश्वरज्ञाने इति आत्मा इत्युक्ते परमात्मनि अपि यदा वयं स्वीकर्तुं शक्नुमः खलु अतः ज्ञानत्वजातिः ईश्वरप्रत्यक्षे वर्तते स तु नित्यमेव भवति अतः चतुः क्षणवृत्ति आवृत्तिजातिः तत्र न भवति अतः तत्र जन्यपदं दत्तं जन्यपदेन किं भवति चतुः क्षणवृत्ति जन्यपदं किं भवति शब्दत्वं ज्ञानत्वं सुखत्वम् इत्यादि जातेः भवति तादृशजातिमत्वस्य चतुः क्षणवृत्तिजन्य आवृत्तिरेव रूपादिषु वृत्तिः भवति तत्र यत्र आवृत्तिः भवति तत्र आवृत्तिः तु तदवृत्तित्वभावः रसेतु भवति खलु भवतु रूपेण भवतु किन्तु रसेतु भवति खलु चतुः क्षणवृत्तिजन्य वृत्तित्वभावः रसे भवति खलु इत्युक्ते स तु रूपेण अस्ति इत्युक्ते रूपे विशेषाभावः भवति विशेषाभावः एव अस्माकम् उक्तं रसे तु सामान्याभावः अतः चतुः क्षणवृत्तिजन्य आवृत्तित्वं सामान्याभावः तत्र नास्ति इत्येव वक्तव्यं भवति अस्माकं तदेव किं वदति तत्र अपेक्षाबुद्धिः चतुः क्षणजन्य आवृत्तिजातिमत्वं चतुः क्षणजन्यं
तत्र आवृत्तित्वं तादृशविशेषगुणवत्वं तदर्थत्वम् अपेक्षाबुद्धिः क्षणत्रयं तिष्ठति क्षणचतुष्टयं तु न किमपि जन्यज्ञानं तिष्ठति जन्यज्ञानं सर्वमपि तृतीयक्षणे एव नश्यति चतुर्दक्षणपर्यन्तं न कोऽपि तिष्ठति अतः रूपत्वादिकं तु क्षणचतुष्टयस्य अवस्थायिन्यपि रूपादौ वर्तते इति तद्विलासः अतः रूपत्वादिकं तु तत्र क्षणचतुष्टयं किं तदनन्तरमपि वर्तते खलु इति तत्र परिष्कारं भवति रूपादिषु एवं स्वीकरणीयः न भवति विशेषाभावः तत्र वर्तते सामान्याभावः इति रसेन भवति इति तत्र उक्तम् आसीत् ईश्वरज्ञानस्य चतुः क्षणवृत्तित्वात् ज्ञानत्वस्य तद्वृत्तित्वात् जन्य इत्युक्तम् यदि तृतीयक्षणध्वंसमिति वदामः ईश्वरज्ञानस्य तु नित्यं भवति सर्वदा वर्तते एव तृतीयक्षणपर्यन्तं तृतीयक्षणध्वंसप्रतियोगित्वं तत्र नास्ति तदर्थमेव चतुःक्षणवृत्तित्वं वर्तते ज्ञानस्य ईश्वरज्ञानस्य चतुःक्षणवृत्तित्वं वर्तते तदर्थमेव तत्र जन्यवृत्तित्वम् इत्युक्ते जन्यवृत्तित्वं तद्वृत्तित्व वृत्तित्वात् जन्य इत्युक्ते यदि आकाशजीवात्मनोः साधर्म्यं तदा जन्य इति न वेद यदि शरीरिणां शरीरी इति तु केवलं जीवात्मनि एव खलु भवति परमात्मनि कथं भवति परमात्मनि तत्र अन्वयः कर्तुं किमर्थम् अन्वयः किमर्थं करणीयम् इति यदि वयं चिन्तयामः तदा तु जन्यत्वम् इति न देयं जन्यपदस्य आवश्यकता नास्ति तदैव यदि ज्ञानं विहाय इच्छा द्वेषं कृति एतत् सर्वं वयं स्वीकुर्मः द्वेषत्वादिकम् आदाय आत्मनि तत्र लक्षणसमन्वयः भवति यतः तेषां तु क्षणद्वयावस्थायुक्तमेव वर्तते तृतीयक्षणे ध्वंसप्रतियोगित्वमेव वर्तते इति कारणात् चतुर्दक्षणे तदेव द्वित्वादीनामपि चतुर्दक्षणे नास अभ्युपगमात् द्वित्वादीनामपि तदा भवति खलु अत्र किमर्थं समाधानं किम् इत्युक्ते तद्वारणा एव वयं विशेषाय पदं तत्र उपयुक्तं खलु द्वित्वादिषु विशेषत्वं नास्ति विशेषगुणेषु एव विशेषगुणानां एव तथा नासः स्यात् इत्युक्ते त्रिक्षणवृत्तित्वं वा यदि सामान्ये जीवात्मनि आकाशे वक्तव्यं चेत् त्रिक्षणवृत्तित्वं वा वक्तव्यं तदेव अलम् इच्छात्वादिकमादाय आत्मनि लक्ष्मणसमन्वयात् यदि इच्छात्वादिकं वर्तते खलु द्वेषः इच्छा प्रकृतिः एतत् सर्वं क्षणद्वय अवस्था एव भवति इति कारणात् तत्र न दोषः स्यात् अतः त्रिक्षणवृत्तित्वं वक्तुं शक्यते रूपद्रवत्वप्रत्यक्ष योगिनप्रदमास्त्रयः गुरुणी द्वे रसगति द्वयोर्नैमित्तिको द्रवः इति कारिका प्रथमाः त्रयः पृथिवी अप तेजः तेषु रूपवत्वं द्रवत्ववत्वं प्रत्यक्षविषयत्वं च साधर्म्यम् इति द्वे गुरुणी रसवति द्वे पृथिवी अप तेषु गुरुत्ववत्वं रसवत्वं च वर्तते द्वयोः पृथिव्यां तेजसि च नैमित्तिकद्रवत्ववत्वं वर्तते इत्युक्ते मुक्तावली रूपद्रवत्वेति पृथिव्यप्तेजसां रूपवत्वं द्रवत्ववत्वं प्रत्यक्षविषयत्वं च इत्यर्थः इति प्रत्यक्षविषयत्वं तत्र वर्तते न च चक्षुरादीनां भर्जनकपालस्थवर्णेः ऊष्मणश्च रूपवत्वे किं मानम् इति वाच्यं तत्रापि तेजस्त्वेन रूप अनुमानात् तदाप्ते चक्षुरिन्द्रियम् अस्ति खलु चक्षुरिन्द्रियं न केनापि दृश्यते अतीन्द्रियं भवति इन्द्रियाणि अतीन्द्रियाणि भवन्ति अतः चक्षुः अन्तः यः इन्द्रियम् अस्ति तत्र यदि तत्तु पृथिवी विषये यदि उच्यते चेत् चक्षुरादीनां यदि पृथिवीत्वम् अस्ति चेत् तत्र पृथिव्यां रूपवत्वम् इत्युक्तं किमर्थम् अस्माकं रूपवत्वं चक्षुरिन्द्रियस्य रूपवत्वं न दृश्यते यदि भर्जनकपालस्थवर्णे भर्जनकपाले यदि पाकं भवति वह्निः वर्तते चेत् तदनन्तरं पाकानन्तरं तत्र वह्निः नास्ति वह्निः उपशम्यते तदनन्तरमपि यदि भर्जनकपालं वयं स्पृशामः तत्र उष्णत्वं हस्तयोः जलनं भवेत् खलु तत्र उष्णत्वं प्रतीयते खलु किन्तु तत्र वह्नेः रूपं वह्नेः रूपत्वं वर्तते चेत् भर्जनस्तव कपालवह्नेः रूपत्वं किमर्थं न दृश्यते
यदि ऊष्मणः च ऊष्मणः यदि विवाहकाले वयं बहिः गत्वा पश्यामः चेत् ऊष्मणः अस्मात् श्वासनिश्वासयोः तत्र ऊष्मणः तत्र वर्तते वा रूपं वर्तते वा दृश्यते वा इति चेत् न वर्तते। अतः चक्षुरादीनां भर्जनकपालस्थवर्णेः ऊष्मणस्य रूपवत्वे किं प्रमाणं? भवता उक्तं किम् उक्तं तत्र तेजसि रूपवत्वं वर्तते इत्युक्तं, जले रूपवत्वं वर्तते इत्युक्तं, पृथिव्यां रूपवत्वं वर्तते इत्युक्तं। तत्र रूपं कुत्रापि न दृश्यते, तत्र प्रमाणं किम् इति न वाच्यम्। एवं न वक्तुं तत्रापि तेजस्त्वेन रूप अनुमानात् तत्र तेजस्त्वम् अस्ति इति अनुमानेन वयं साधयामः। यदा चक्षुः रूपवत् तेजस्त्वात् चक्षुषि रूपम् अस्ति तेजस्त्वात् भर्जनकपालस्थवनिः रूपवान् तेजस्त्वात् ऊष्मा रूपवान् तेजस्त्वात् इति अनुमानेन तत्र रूपत्वं साध्यते इति। एवं वायुवानीत पृथिवी जलतेजो भागानामपि पृथिवीत्वादिना रूप अनुमानं बोध्यम्। एवमेव वायु आनीत वायुना आनीतं भवति किं सुगन्धः वा दुर्गन्धः वा शैत्यं वा औष्ण्यं वा वायुना आनीतं भवति। यदि वायु आनीत पृथिवीभागं किं दुर्गन्धः वा सुगन्धः? गन्धः कुत्र वर्तते? गन्धः पृथिव्याः खलु लक्षणम्, अन्यत्र कुत्रापि न वर्तते इति खलु अस्माकं निर्धारणं भवति। अतः वायुवानीत पृथिवीभागं गन्धः पृथिवीभागं सुगन्धः भवतु दुर्गन्धः भवतु किन्तु गन्धः पृथिव्यां वर्तते खलु। अतः पृथिवीभागं वायौ पृथिवीभागादेव पृथिवीभागं वर्तते इति कारणादेव गन्धवत्वं प्रतीयते इति स्वीकरणीयं। तदैव शीतः वायुः वाति इति वदामः, वायोः शीतत्वं वर्तते वा इति चेत् वायौ ये सम्मिलिताः जलकणाः वर्तन्ते जलभागाः जलस्यैव शैत्यं वर्तते न तु वायोः। अतः जलभागकारणादेव तत्र शीतः वायुः वाति इति वयं वदामः। तदेव औष्ण्यं वर्तते चेत् वायौ उष्णता वर्तते वा? उष्णता तेजसः स्वभावं खलु। अतः तत्र तेजोभागं वर्तते इति कारणादेव तत्र औष्ण्यं प्रतीयते इति। पृथिवीत्वादिना इत्युक्ते पृथिवीत्वात् गन्धवान् वायुः गन्धवान् तत्र वायौ गन्धत्वं वर्तते इति चेत् गन्धः तत्र वर्तते चेत् पृथिवीत्वात्। तथैव अत्रापि जलतेजोभागः शैत्यं वर्तते चेत् जलत्वात्, औष्ण्यं वर्तते चेत् तेजस्त्वात् इत्यादि रूपानुमानं तत्र अस्माभिः कर्तव्यं भवति। न च घटादौ धृतसुवर्णादिभिन्ने तेजसि च द्रवत्ववत्वम् अव्याप्तम् इति वाच्यम्। यदा पूर्वपक्षः वदति भवता किमुक्तं? पृथिव्यां जले तेजसि च रूपत्वं वर्तते द्रवत्वमपि वर्तते, द्रवत्वमपि तत्र वर्तते इति उच्यते खलु। घटः पृथिवी खलु, धृतसुवर्णादिः तेजः खलु, तत्र द्रवत्वं तद् धृतसुवर्णादि भिन्नं तेजः वर्तते खलु। यदि वह्निः वर्तते तत्र तेजः तत्र द्रवत्वं वर्तते वा? वह्नौ अस्ति। घटे द्रवत्वं वर्तते वा? कथं वक्तुं शक्यते? पृथिव्यां तु द्रवत्वं वर्तते, तेजसि द्रवत्वं वर्तते इति कथं भवता वक्तुं शक्यते? तत्र अव्याप्तं खलु भवतः लक्षणम् इति तेषां वादः। न वाच्यमेवम्, एवं न कर्तव्यं। यतः द्रवत्ववद्वृत्ति द्रव्यत्वव्याप्य जातिमत्वस्य विवक्षितत्वं। तत्र परिष्कारः एवं करणीयः भवति। द्रवत्ववद्वृत्ति द्रव्यत्वव्याप्य जातिमत्वं, तादृशजातिमत्वं तेषु अपि वर्तते इति। तदेव तत्र विवरणं दत्तं। धृतजतुप्रभृतिषु पृथिवीषु घृतम् इत्युक्ते तत्र नैमित्तिकद्रवत्वमेव खलु पृथिव्यां वर्तते, पृथिव्यां तेजसि च। घृतम् इत्युक्ते अस्माभिः ज्ञातमेव। तदा घृत जतु इत्युक्ते लाक्ष अपि द्रवं भवति खलु तपनेन। अतः घृतजतुप्रभृतिषु पृथिवीषु द्रवत्वं वर्तते वा न वा? वर्तते। जलेषु सांसारिकद्रवत्वं वर्तते। धृतसुवर्णादौ
द्रवीभूतसवर्णादौ द्रवत्वं वर्तते वा न वा तेजसि वर्तते अतः तेजसि च द्रवत्वसत्त्वात् तत्र द्रवत्वं वर्तते इति कारणात् च पृथ्वीत्वादिसत्त्वात् तदादाय पृथ्वीत्वादिषु एतत् द्रवत्वसत्त्वं वर्तते इति आदाय सर्वत्र एवं लक्षणसमन्वयः तत्र कर्तव्यः भवति इति न च प्रत्यक्षविषयत्वम् इदानीं द्रवत्वमपि सम्पूर्णं रूपवत्वं किम् इति तत्र उक्तमासीत् तदनन्तरं रूपानन्तरं किं वर्तनं द्रवत्वम् इदानीं प्रत्यक्षविषयत्वे आगच्छति न च प्रत्यक्षविषयत्वं परमाण्वादौ अव्याप्तम् अतिव्याप्तं च रूपादौ पूर्वपक्षः वदति भवतः प्रत्यक्षविषयत्वं पृथिव्याम् अस्ति जले अस्ति तेजसि अस्ति इति भवता उक्तं खलु यदि एवम् अस्ति चेत् पृथिवीपरमाणुषु किमर्थं तत्र रूपं न दृश्यते किमर्थं तत्र प्रत्यक्षता नास्ति इति तस्य वादः परमाणुवादौ वयमपि एकत्र एवमेव वदामः तत्र परमाणुवादौ तत्र स्वरूपयोग्यता अपि अस्ति रूपत्वम् अस्ति किन्तु महत्त्वाभावात् तत्र प्रत्यक्षः न भवति इति अस्माभिः उक्तमेव एकत्र सः पूर्वपक्षवति परमाणुवादौ अव्याप्तं परमाणुवादौ प्रत्यक्षता नास्ति पृथ्वीपरमाणुवादौ कथं वर्तते इति भवता वक्तुं शक्यते तदा रूपादिगुणेषु तत्र प्रत्यक्षत्वं वर्तते खलु तत्र अतिव्याप्तं खलु इत्युक्ते चाक्षुषलौकिकप्रत्यक्षविषयवृत्तिद्रव्यत्वव्याप्य जातिमत्वस्य विवक्षितत्वात् तत्र एवं वक्तव्यं भवति चक्षुषा दृश्यमानं चक्षुरेव तत्र चक्षुरिन्द्रियेण एव गम्यते लौकिकप्रत्यक्षविषयवृत्ति लौकिकप्रत्यक्षमेव तत्र मानसप्रत्यक्षं वा यौगिकप्रत्यक्षं वा न भवति लौकिकप्रत्यक्षविषयवृत्ति द्रव्यत्वव्याप्य जातिमत्वं तादृशजातिमत्वं तत्र वर्तते इति किमर्थं चलो लौकिकप्रत्यक्षविषयवृत्ति इति वदामः चेदेव अलं खलु किमर्थं चाक्षुष लौकिकप्रत्यक्षं चक्षुषा एव खलु भवति चाक्षुषा इति पदस्य आवश्यकता इत्युक्ते आत्मनि अतिव्याप्तिवारणाय आत्मनि सुखः दुःखः सर्वमपि प्रयत्नम् इच्छा सर्वमपि अनुभूयते खलु तत्र प्रत्यक्षं भवति खलु आत्मनः संयोगे तत्र आत्मनि भवति प्रत्यक्षं किन्तु तत्र लौकिकप्रत्यक्षं वर्तते वा चक्षुषा लौकिकप्रत्यक्षमेव वर्तते किन्तु चक्षुषा प्रत्यक्षं वर्तते वा मनसा प्रत्यक्षं तत्र आत्मनि अतः चाक्षुषप्रत्यक्षम् इति आत्मनि अतिव्याप्तिवारणाय चाक्षुषपदस्य तत्र स्वीकरणीयं भवति गुरुणी इति गुरुत्ववत्वं रसत्ववत्वं च पृथिवीजलयोः इत्यर्थः द्वे इत्युक्तं खलु पृथिवीजलयोः गुरुत्वत्वं वर्तते रसवत्वमपि वर्तते इति न च घ्राणेन्द्रियादीनां वायुवानीत पृथिव्यादिभागानां च रसादिमत्वे किं मानम् इति वाच्यं घ्राणेन्द्रियम् अस्ति घ्राणेन्द्रियादीनां वायु आनीत वायुना सुगन्धः दुर्गन्धः आनीतं भवति तादृशपृथिवीभागानां च रसादिमत्वे रसादि स्फुरणं भवति खलु तादृशे किं मानं तत्र प्रमाणं किं तत्र गुरुत्वं वर्तते द्वे रसवती इत्युक्तं खलु रसत्ववत्ते किं मानं तदैव गन्धत्व तत्र गन्धवत्ते किं मानं वायुवानीत पृथिव्यादिभागानां च पृथिव्यादि इत्युक्ते जलतेजसि भागानां च रसादिमध्ये किं मानम् इति न वाच्यं यथा तत्रापि पृथिवीत्वादिना तदनुमानात् गन्धवत् पृथिवीत्वात् रसवत् जलत्वात् उष्णवत् तेजस्त्वात् इत्र केवलम् अत्र गुरुणि गुरुत्ववत्वं रसत्वत्वमेव तत्र उक्तमासीत् द्वयोरिति पृथिवी तेजसोरित्यर्थः द्वयोः पृथिवी तेजसोः न च नैमित्तिकद्रवत्वं घटादौ वह्न्यादौ च अव्याप्तं नैमित्तिकद्रवत्वम् यदि पृथिव्याम् अस्ति चेत् घटादिषु कथं न वर्तते यदि तेजसि वर्तते चेत् वह्न्यादौ कथं नैमित्तिकद्रवत्वं वर्तते न इति न वाच्यं यतः नैमित्तिकद्रवत्वसमानाधिकरण द्रव्यत्वव्याप्य जातिमत्वम् इति वक्तव्यं भवति तादृशजातिमत्वं स्वीकृत्य अस्माकं लक्षणे दोषवार्तं करणीयं भवति आत्मानो भूतवर्गाश्च विशेषगुणयोगिनः यदुक्तं यस्य साधर्म्यं वैधर्म्यम् इतरस्य तत् आत्मनः भूतवर्गस्य आत्मानः इति बहुवचने उक्तं
आत्मा आत्मानो आत्मनः इति। भूतवर्गाः इत्युक्ते पञ्चभूताः पृथिव्यप्तेजो वायुवाकाशः। येषु पृथिव्यप्तेजो वायुवाकाशाः आत्मा च विशेषगुणयोगिनः तदेव उच्यते पृथिव्यप्तेजो वायुवाकाशात्मनो विशेषगुणवत्वम् इत्यर्थः। यदुक्तं यस्य साधर्म्यं यदुक्तं यस्य यत् साधर्म्यमिति अस्माभिः उक्तं तत् इतरस्य यत्र नोक्तं तेषां तु वैधर्म्यमेव भवेत्। इत्युक्ते ज्ञेयत्वादिकस्य किम् अवाच्यं ज्ञेयत्वं वर्तते प्रमेयत्वं वर्तते अभिधेयत्वं वर्तते खलु। इत्युक्ते ज्ञेयत्वादिकं केवलान्मीनः एतत् ज्ञेयत्वम् अभिधेयत्वं प्रमेयत्वं विहाय ते तु सर्वत्र वर्तते एव सप्तपदार्थेषु वर्तन्ते एव। अतः तान् विहाय यदुक्तं यस्य साधर्म्यम् इतरस्य तदेव वैधर्म्यं भवेत् इत्युक्तं। धन्यवादाः। सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत्।